जश झषि इति सूत्रम् अधीतम्। झलां जश झषि इति सूत्रम् अस्माभिः अधीतम्। तत्र वयं सु ध ध य उपास्यः इत्यत्र अनचि च इत्यनेन यः धकारद्वयं यत् जातमासीत् तस्य स्थाने झलां जश झषि इत्यनेन पूर्वधकारस्य स्थाने दकारं कृतवन्तः। तो तदेव पुस्तके अपि लिखितमासीत् झलां जश झषि स्पष्टं पुनः इति पूर्वधकारस्य दकारः। एतावत् अस्माकं जातः आसीत्। पुनः मया उक्तमासीत् यत् अहं झलां जश झषि इत्यस्य कांचन उदाहरणानि कानिचन दर्शयिष्यामि। यद्यपि झलां जशो अन्ते इत्यस्यापि उदाहरणं दातव्यमासीत्, किन्तु पूजा भगिन्या तत् ग्रुप् मध्ये प्रेषितम् आसीत्, अतः तदहं न चर्चयामि। पुनः एतत् झलां जश झषि इत्यस्य उदाहरणान्तरं पश्यामः वयं। तो प्रथमम् उदाहरणं पश्यामः दोग्धव्य। कः प्रयोगः भवति? दोग्धव्य। अत्र दुः धातुः वर्तते। कः धातुः अस्ति? दुः धातुः अस्ति। पुनः तव्य प्रत्ययः अस्ति। दुः धातुः तव्य प्रत्ययः च। इदानीं धातु प्रत्यययोः यदा मेलनं भवति तदा पदनिष्पत्तिः न भवति। अतः पद निष्पादनात् पूर्वम् एव कार्यमिदं विधीयमानम्। अतः पदान्तस्य कार्यं नास्ति अयं। पदस्य अन्तः एव कार्यं जायमानम् अस्ति। अतः झलां जश झषि इत्यस्य विषयः भवति। तो दुः धातुः तव्यत् प्रत्ययः। पुनः एकं सूत्रमस्ति, शृण्वन्तु केवलं। यत्र अस्माकं विषयः अस्ति तत्र अस्माकम् अवगमः भविष्यति। तो दुः धातोः दादेर् धातोर्घः इति सूत्रमस्ति। तेन हकारस्य घकारः भवति, अतः दुघ् इति रूपं भवति। पुनः पुगन्त लघुपधस्य च इति सूत्रमस्ति। तेन उकारस्य गुणे कृते दोघ् इति रूपं भवति। पुनः दोघ् इति जातः दोघ्। पुनः तव्य अस्ति। तो एकं सूत्रमस्ति, झषश् तथोर्धोधः इत्युक्ते झष प्रत्याहारानन्तरं तकार थकारयोः धकारः भवति इति अनेन विधीयते। अतः तव्य इत्यस्य धव्य जातम्। इदानीं दोघ् धव्य इति स्थिते अस्माकं झलां जश झषि इत्यस्य विषयः आयाति। पुनः अयं घकारः झल प्रत्याहारे आयाति न वा? घकारः झल प्रत्याहारे आयाति वा? आयाति। आम्, सत्यं। पुनः धकारः झष प्रत्याहारे आयाति न वा? धकारः आयाति, सत्यं। तो अयम् अस्माकं झल, पुनः अयं धकारः झस्। तो झलः स्थाने किं जश् भवेत्? धकारस्य स्थाने किम जश् भवति? धकार के स्थान पर कौन सा जश् होता है? यह अस्माभिः आम्, दकारः। तो दकारः भविष्यति। दकारः नहीं, घकारः अस्ति। क्षम्यताम्, एतत् तु घकारः अस्ति खलु। घकारस्य स्थाने गकारः भविष्यति खलु। आम्, गकारः भविष्यति, जातम्। तो झलां जश झषि इत्यनेन घकारस्य गकारः कृतः। पुनः गकारे कृते वर्णसम्मेलनेन दोग् ग इति हलन्तं भवति। दोग् धव्य। पुनः सुप्रत्ययः आयाति। दोग्धव्य इति रूपं भवति। स्पष्टं खलु? तथैव लभ धातोः। आम्, किं स्पष्टं वा? लभ धातोः तव्य प्रत्ययं कुर्मः चेत् तथैव झषस्तथोर्धोधः इत्यनेन तकारस्य धकारः भवति। तो लभ धव्य इति स्थितिः भवति अस्माकम्। इदानीं भकारः झल प्रत्याहारे आयाति न वा?
भकारः झल् प्रत्यय आयाति, सत्यम। तो अयम अस्माकं झल्, पुनः धकारः झष् प्रत्याहारे आयाति, तो झल् प्रत्याहारानन्तरं झष् प्रत्याहारस्य वर्णः अस्ति, अतः अस्य झष् भविष्यति। तो भ इत्यस्य स्थाने किं झष् भवेत्? बकारः। सुन्दरम्। तो बकारः जाता है। इदानीं वर्ण सम्मेलनं कुर्मः चेत् लब्धव्य इति रूपं भवति। पुनः सुप्रत्ययः आयाति, लब्धव्यः इति रूपं भवति। तथैव बोद्धव्य इति रूपम् अस्ति। अत्र बुध धातुः अस्ति। बुध धातोः पूर्वं बोध भवति। पुगन्त लघुपदस्य च इत्यनेन गुणे कृते बोध इति रूपं भवति। पुनः तव्य इत्यस्य पूर्ववत् एव झषस्तथोर्धोधः इत्यनेन धव्य भवति। तो बोध धव्य इति स्थिते अयं झल् भवति, पुनः अनन्तरं झष् भवति, तो धकारस्य स्थाने जश् भवति। किं जश् भवेत् अत्र? दकारः। सुन्दरम्। तो वर्ण सम्मेलनेन बोद्धव्य, बोद्धव्य इति रूपं भवति, पुनः सुप्रत्ययः आगच्छति, बोद्धव्यः इति रूपं निष्पद्यते। एवं प्रकारेण अस्माकं झलां जश् झषि इत्यस्य उदाहरणं वयं द्रष्टुं शक्नुमः। यतोहि अत्र किम् अस्ति, झलां जश् झषि इति सूत्रं स्वतन्त्रतया न प्रवर्तते, अपि तु सूत्रान्तर सहकारेणैव तस्य प्रवृत्तिः प्रायः भवति। अर्थात् प्रक्रियाकाले पूर्वं सूत्रं किमपि प्रवृत्तं भवति, तदनन्तरम् एव झलां जश् झषि इत्यस्य विषयः आयाति। यथा शुद्ध्युपास्य इत्यत्र वयं दृष्टवन्तः, पूर्वम् अनचिच इत्यस्य प्रवृत्तिः जाता, तदनन्तरं द्वित्वकरणात् परं झलां जश् झषि इत्यस्य विषयः उत्पन्नः। तथैव पूर्वं सूत्रान्तरं प्रवृत्तं भवति, तदनन्तरम् एव झलां जश् झषि इत्यस्य विषयः आयाति। अतः अस्य उदाहरणम् एकत्रीकृत्य क्वापि लिखितं नास्ति, अपि तु तत्तत् स्थलेषु वयं द्रष्टुं शक्नुमः। एतत् उदाहरणं प्रायः कृदन्तस्थलस्य आसीत्, अन्यत्रापि वयम् एवमेव अन्वेष्टुं शक्नुमः। अस्तु, इदानीम् अग्रे चलामः। अस्माकम् अग्रिमं सूत्रमस्ति संयोगान्तस्य लोपः। अत्र पश्यन्तु, अस्माकं किं जातमासीत्? सु द ध य उपास्यः इति स्थितिः आसीत् अस्माकं। तो अयं संयोगः अस्ति वा? एतत् त्रयं संयोगः कथं एकैकशास्त्र आम्, हलोनन्तराः संयोगः इति सूत्रमस्ति। तेन अज्भिः अव्यवहितस्य हलः संयोगसंज्ञा भवति। तो अयम् अस्माकं संयोगः अस्ति। तो यदा संयोगः जातः, तो एकं शास्त्रम् अत्र उपस्थितं भवति, संयोगान्तस्य लोपः। संयोगान्तस्य लोपः। तो अत्र पदद्वयम् अस्ति। संयोगान्तस्य लोपः इत्यत्र कति पदानि सन्ति? पदद्वयम् अस्ति। संयोगान्तस्य इति एकं पदं, षष्ठ्यन्तं पदमस्ति, षष्ठ्येकवचनान्तं। पुनः लोपः इति द्वितीयं पदमस्ति, प्रथमैकवचनान्तम्। अत्र किम् अस्ति? सूत्रमिदं सन्धिविधायकं नास्ति, संहिताविधायकं नास्ति। अतः अत्र खण्डत्रयं यद् अस्माभिः विचारितं पूर्वं, स्थानी, निमित्तम्, आदेशश्च, एतत् खण्डत्रयम् अत्र न लभ्यते, यतोहि सन्धिविधायकं सूत्रं नास्ति, अपि तु लोपविधायकं शास्त्रमिदं। तो साक्षात् एतस्य अयम् अर्थः दृश्यमानम् अस्ति यत् संयोगान्तस्य लोपः भवति इति अस्माभिः पुरतः दृश्यते अर्थः। किन्तु अत्र पदस्य एकम् अधिकारसूत्रमस्ति। पदस्य
इति अधिकारसूत्रमस्ति। अस्य अधिकारः अत्र आयाति। अतः सूत्रस्य स्वरूपं भवति संयोगान्तस्य पदस्य लोपः भवति इति। अयं संयोगान्तस्य इति समस्तं पदमस्ति। कीदृशं पदमस्ति? समस्तं पदम्। अस्य विग्रहः भवति संयोगः अन्ते यस्य, संयोगः अन्ते यस्य तत् संयोगान्तं तस्य संयोगान्तस्य। संयोगः अन्ते यस्य तत् इत्येवं प्रकारेण अत्र बहुव्रीहि समासः वर्तते। संयोगः अन्ते यस्य, यस्य अन्ते संयोगः वर्तते, तादृशस्य पदस्य लोपः भवति इति सूत्रस्य अर्थः आगतः। संयोगः यस्य पदस्य अन्ते भवति तस्य लोपः भवति। तो अनेन किम् आगम्यमानमस्ति यत् सम्पूर्णस्य पदस्य लोपः भवति इति। सम्पूर्णस्य पदस्य लोपः भवति इति इदानीम् आयाति। अस्य अर्थदर्शनेन यदा वयम् उक्तवन्तः संयोगः अन्ते यस्य पदस्य तस्य लोपः भवति इत्येवम् अस्य अर्थः आगतः। तो तस्य लोपः भवति इत्युक्ते पदस्य सम्पूर्णस्य लोपः भवति इति आगतम्। तो सु एतत् अत्र लिखितमेव त्यजामि। सु द ध य उपास्य इति एकं पदमस्ति, इति अपरं पदमस्ति। यतोहि अत्र समासः जातः आसीत् खलु, सुधीभिः उपास्यः इति अस्माभिः तृतीया तत्पुरुषसमासः कृतः आसीत्। तो अत्र एतत् पदं भवति। तो इदानीं संयोगान्तस्य लोपः इति सूत्रेण किम् आयाति? अत्र पश्यन्तु, एतत् पदमस्ति। तो संयोगः अन्ते यस्य, अस्य पदस्य अन्ते संयोगः अस्ति खलु, अन्तः भवति परभागः। यस्मात् परं नास्ति स अन्तः और यस्मात् पूर्वं नास्ति स आदिः इत्येवं गृह्यते। तो इस अर्थात जिसके बाद में कुछ भी नहीं हो उसको अंत कहा जाता है, और जिससे पहले कुछ और नहीं हो उसको आदि कहा जाता है। तो यहाँ सु से पहले कुछ और नहीं है, तो इसलिए सु पद का आदि है। किंतु द ध य इस संयोग के बाद कुछ नहीं है, पद तो खत्म हो गया ना। पदम अस्माकं समाप्तं खलु, द्वितीयं पदमिदं उपास्य इति। तो ये एक पद जो है, एक पद तो समाप्त हो जाता है यहाँ पर य के बाद। तो यहाँ संयोग जो है वो पद के अंत में है। पद के अंत में संयोग है यहाँ। तो संयोग अन्ते यस्य तत् संयोगान्तं तस्य। तो संयोग अन्ते यस्य तत् संयोगान्तं तस्य मतलब इसका, पूरे का। संयोग है अंत में जिसके, उसका। तो जिसके किसके अंत में है? ये पूरे सुद धय के अंत में है संयोग। यथा अस्माभिः कृतम् आसीत् न, इत्युक्ते अन्त्येन इतः सह आदिः। तो अन्त्येन इतः सह आदिः पूर्णम् अच् भवति। वैसे ही यहाँ पर संयोगः अन्ते यस्य, ये पूरा सुद धय ये समुदाय होगा। तो संयोग अन्ते यस्य तस्य पदस्य, ये पद भी है, तो इस पद का लोप होना चाहिए। संयोगान्तस्य लोपः इति सूत्रेण अस्य पदस्य लोपः प्राप्यते। किन्तु अत्र पुनः एकं सूत्रम् उपतिष्ठते। अलून्ति, अस्य अर्थः स्पष्टः खलु? तो किमिति?
आम् उपास्य यतोहि अत्र अस्माभिः कार्यं न विधातव्यम्, अतः उपास्य इति तद्वत् तिष्ठति एतावता। मध्ये यदा कार्यं कुर्मः तो उपास्य तथैव तिष्ठति। तो अत्र सुदधय इति संयोगान्तं पदं, तो संयोगान्तस्य लोपः इति सूत्रं वदति यत् संयोगान्तस्य पदस्य लोपः भवतु, तो अस्य सम्पूर्णस्य लोपः भवेत्। अस्य अर्थं पश्यामः पूर्वं वयं एतत् पुस्तके लिखितं संयोगान्तस्य लोपः इति सूत्रं लिखितं, पुनः अस्य अर्थः लिखितः संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात्। अत्र तदन्तस्य इति यत् लिखितं तस्य इदानीं द्वितीयं सूत्रम् आगच्छति तदन्तस्य इति ज्ञापयितुं। सामान्येन संयोगान्तस्य लोपः इत्यस्य अर्थः अयमेव जातः संयोगान्तं यत् पदं तस्य लोपः। तो पुनः सम्पूर्णस्य लोपः प्राप्तः आसीत्, तो तद् वारयितुं द्वितीयं सूत्रम् आगच्छति अस्माकम् अलोन्त्यस्य। किं सूत्रमस्ति? अलोन्त्यस्य। अलोन्त्यस्य अत्र अलः इति एकं पदम्, अन्त्यस्य इति द्वितीयं पदम्। एवं प्रकारेण पदद्वयम् अस्ति अत्र। अलः अलः इति षष्ठ्यन्तं पदं भवति, पुनः अन्त्यस्य अन्त्यस्य इति द्वितीयं पदं भवति, एतदपि षष्ठी एकवचनान्तम्। अस्तु, अलोन्त्यस्य नास्ति, अलोन्त्यस्य अस्ति। तो अलः इति एकं पदम्, अन्त्यस्य इति द्वितीयं पदम्। तो अस्य अन्वयः एवं भवति अन्त्यस्य अलः। पुनः अलः इति षष्ठ्यन्तं पदमस्ति, अतः अत्र किम् अस्ति? अलोन्त्यस्य इति सूत्रात् पूर्वम् एव साक्षात् षष्ठी स्थाने योगा इति सूत्रमस्ति अस्माकम्। अतः ततः षष्ठी स्थाने योगा इति सूत्रात् षष्ठी पुनः स्थाने इति द्वयमपि पदम् अनुवर्तते। कुतः? षष्ठी स्थाने योगा इत्यतः। तो अयं पुनः षष्ठी अस्माभिः पठितम् आसीत्, एतद् दृष्टं बहुधा यत् अनुवर्तमानं यत् पदं भवति कि जिसकी अनुवृत्ति आती है सूत्रांतर से, उसका हम विभक्ति विपरिणाम करते हैं अपने अर्थ प्रयोजन के अनुसार। कि जैसे विभक्ति हमको अर्थ करने के लिए अपेक्षित होती है, हम वैसे विभक्ति वहां करते हैं। तो ये षष्ठी जो है, षष्ठी का तृतीयांततया विपरिणाम हो जाता है। षष्ठी का क्या हो जाता है? तृतीयांत रूप यहाँ आता है। तो षष्ठ्या, षष्ठ्या ये पद हमको मिलता है, षष्ठ्या। फिर यहाँ पर षष्ठी के द्वारा तो तृतीया को देखकर निर्दिष्टे इस क्रिया का अध्याहार होता है। निर्दिष्टे इस क्रिया को हम कल्पना कर लेते हैं इस क्रिया की कि ये क्रिया यहाँ पर है। तो षष्ठ्या निर्दिष्टे क्रिया की यहाँ पर कल्पना की जाती है। तो षष्ठ्या निर्दिष्टस्य ऐसा कर लेते हैं। ठीक, स्थाने स्थाने ही रहता है। तो एतावता अस्माकम् आगतम् षष्ठ्या निर्दिष्टस्य अलः स्थाने। यहाँ पर षष्ठी को मैं हटा सकती हूँ। अलह स्थाने, तो आदेश की बात चल रही है अभी, है ना? संयोगान्तस्य लोपः, ये लोप का विधान कर रहा था। तो अस्य लोपस्य
नियमस्यैव नियमनं कर्तुम् अलोन्त्यस्य इति सूत्रम् आगतम्। तो नियमः कस्य विषये क्रियमाणः अस्ति? आदेशस्य विषये। तो आदेश हमारा यहाँ आ जाएगा। तो षष्ठ्या निर्दिष्टस्य अलः स्थाने अस्तु, एतत् पश्यामः। षष्ठ्या निर्दिष्टस्य अलस्य अन्त्यस्य षष्ठ्या निर्दिष्टस्य अन्त्यस्य एतत् त्यजन्तु। एवं भवन्तः स्वस्य पुस्तिकायाम् एतत् संख्यां दातुं शक्नुवन्ति। षष्ठ्या निर्दिष्टस्य अन्त्यस्य अलः स्थाने इति एतावत् आगतम्। तो आदेशस्य चर्चा चलति, अतः स्थाने आदेशः इति अन्वयः भविष्यति। आं वदामि। पश्यन्तु, अत्र अलः इति एकं पदम्, अन्त्यस्य इति द्वितीयं पदम्। पुनः षष्ठी स्थाने योगा इति सूत्रेण षष्ठी स्थाने इति पदद्वयम् अनुवृत्तम्। तो षष्ठी इति यत् पदमस्ति तस्य तृतीयान्ततया विपरिणामः। तो षष्ठ्या इति रूपम् आगतम्। तो षष्ठी द्वारा किं भवति? तो षष्ठ्या इति पदं दृष्ट्वा निर्दिष्टस्य इति क्रियायाः अध्याहारः क्रियते प्रयोजनानुगुणम्। तो षष्ठ्या निर्दिष्टस्य इति खण्डः अस्माकं प्रथमः खण्डः आगतः। षष्ठ्या निर्दिष्टस्य, पुनः अग्रे किम् अस्ति? षष्ठ्या निर्दिष्टस्य स्थाने यः आदेशः, एवं अन्वयं कुर्वन्तु। षष्ठ्या निर्दिष्टस्य स्थाने यः आदेशः स अन्त्यस्य अलः भवति इत्येवं कर्तुं शक्यते अस्माभिः। षष्ठ्या निर्दिष्टस्य स्थाने यः आदेशः स अन्त्यस्य अलः भवति। तो षष्ठ्या निर्दिष्टस्य स्थाने यः आदेशः, संयोगान्तस्य इति पदम् अस्माकं षष्ठ्यन्तम् अस्ति। संघटय्य पश्यामः, आयास्यति। तो षष्ठ्या निर्दिष्टस्य स्थाने, तो षष्ठ्यन्तं पदं किम् अस्ति अस्माकं? संयोगान्तस्य इति पदम्। संयोगान्तस्य इति पदं कीदृशम् अस्ति? षष्ठ्यन्तम् अस्ति। तो षष्ठ्यन्तम् अस्ति। तो संयोगान्तस्य इति षष्ठ्या निर्दिष्टं पदम् अस्ति। षष्ठ्या निर्दिष्टस्य स्थाने, तो संयोगान्तस्य स्थाने अस्माभिः किं करणीयं? लोपः करणीयः। तो षष्ठ्या निर्दिष्टस्य स्थाने विधीयमानः आदेशः, षष्ठ्या निर्दिष्टस्य स्थाने यः आदेशः अथवा विधीयमानः आदेशः एवं वक्तुं शक्यते, यतोहि आदेशस्य विधानं भवति। तो षष्ठ्या निर्दिष्टस्य संयोगान्तस्य इति पदेन निर्दिष्टस्य स्थाने विधीयमानः लोपरूपः आदेशः कस्य भविष्यति? अन्त्यस्य अलः स्थाने भविष्यति। अन्त्यस्य अलः भविष्यति। तो संयोगान्तस्य इति षष्ठ्यन्तपदेन निर्दिष्टः यः लोपरूपी आदेशः इति षष्ठ्यन्तस्य पदेन निर्दिष्टस्य स्थाने, यतोहि अस्माकं किम् अस्ति? संयोगान्तस्य इति पदमस्ति। संयोगान्त ये पद है। तो संयोगान्त पद में कोई लोप नहीं करना है, अपितु संयोगान्त पद से जिसको समझेंगे उसको लोप करने की बात कही जा रही है। तो षष्ठ्या निर्दिष्टं किम? कश्चन संयोगान्तं पदम। संयोगान्तस्य, इससे किसका निर्देश किया जा रहा है? किसी संयोगान्त पद का। तो संयोगान्तस्य पदस्य, ये षष्ठ्या निर्दिष्ट है। तो षष्ठ्या निर्दिष्टस्य संयोगान्तस्य पदस्य स्थाने विधीयमानः आदेशः, षष्ठ्या निर्दिष्टस्य संयोगान्तस्य पदस्य स्थाने विधीयमानः यः आदेशः। कः आदेशः अत्र विधीयमानः?
तो लोप आदेशः अत्र विधीयमानः अस्ति। लोप आदेशः अत्र विधीयमानः अस्ति। तो अयम आदेशः कस्य भविष्यति? अन्त्यस्य अलः भविष्यति। कि ये जो लोप रूपी आदेश कहा गया है वो अंतिम अल को होगा। तो अंत्य अल को होगा तो पूरे पद को जो लोप प्राप्त था ये पूरे पद को ना होकर इसके अंतिम अल को प्राप्त होगा। दीयताम्। अस्तु तर्हि अत्र पश्यामः वयम् अस्य खण्डत्रयम् आगतं प्रायः वाक्यस्य संयोगान्तस्य लोपः अस्ति। तो अलोन्त्यस्य इत्यस्य किम् अस्ति? अर्थः कः? षष्ठ्या निर्दिष्टस्य पुनः स्थाने विधीयमानः आदेशः अन्त्यस्य अलः भवति। अलः भवति अथवा अलः स्यात् इति क्रियायाः अध्याहारः। अयमपि अध्याहृतम्। एष अर्थः अस्माकम् अलोन्त्यस्य इति सूत्रस्य आगतम्। इदानीं पश्यामः संयोगान्तस्य लोपः इति सूत्रे षष्ठ्या निर्दिष्टं किम् अस्ति? तो संयोगान्तस्य इति पदमस्ति। संयोगान्तस्य इति षष्ठ्यन्तं पदम् अनेन निर्दिष्टं किं? संयोगान्तं किंचन पदम। इससे निर्दिष्ट कौन है? निर्देश किसका किया गया है? संयोगान्तस्य इस पद के द्वारा किसी संयोगांत पद का। संयोगान्तस्य ये षष्ठ्यंत पद है पर संयोगान्तस्य इस पद के द्वारा निर्देश किसका किया जाता है? ऐसा कोई पद जिसके अंत में संयोग हो। तो सु द ध य इति पदं भवति खलु। सुदधय इति संयोगान्तं पदं भवति खलु। तो षष्ठ्यन्तं पदं संयोगान्तस्य इति पदं तेन निर्दिष्टं किंचन संयोगान्तं पदं। तो तत् संयोगान्तं पदं किं? सुदधय इति पदं षष्ठ्या निर्दिष्टं। पुनः अस्य स्थाने षष्ठ्या निर्दिष्टस्य स्थाने विधीयमानः आदेशः। तो अस्य स्थाने कः आदेशः विधीयमानः अस्ति? तो लोप रूपः आदेशः। लोपः विधीयमानः अस्ति। तो सुदधय इत्यस्य स्थाने इत्युक्ते एतस्य अस्य स्थाने लोपः भवतु अथवा एतस्य लोपः भवतु समानः विषयः। अतः सुदधय इत्यस्य स्थाने लोपः विधीयमानः अस्ति। तो यः आदेशः विधीयमानः स कस्य भविष्यति? अन्त्यस्य अलः स्यात्। अयं लोपरूपी आदेशः अन्त्यस्य अलः भवेत्। तो अन्त्य अल किम् अस्ति? सु द ध य इत्यत्र अन्तिम अल किम्? यहाँ पर अंत्य अल क्या है? अस्ति। तो अंत्य अल को सह लोपः भविष्यति। यः षष्ठ्यन्तेन लघु कुर्वन्तु। तत् षष्ठ्या निर्दिष्टस्य स्थाने विधीयमानः लोपरूपी आदेशः अन्त्यस्य अलः भविष्यति। तो यकारस्य एतावता लोप प्राप्तः। यकारस्य लोप प्राप्तः। कस्य प्राप्तः? यकारस्य। एतत् किं जातम् इदानीं? पूर्वम् अस्माकं संयोगान्तस्य लोपः आसीत्। तेन सुदधय इति सम्पूर्णस्य स्थाने लोप प्राप्तः।
किन्तु अलोन्त्यस्य इति सूत्रम् आगच्छति। अलोन्त्यस्य इति सूत्रस्य अर्थः एवम् अस्माकं निर्गतः। कथमिति वयं दृष्टवन्तः, एकवारं पुनः द्रक्ष्यामः। तो षष्ठ्या निर्दिष्टस्य स्थाने विधीयमानः आदेशः अन्त्यस्य अलः स्यात्, इत्येवम् अस्य अर्थः आगतः। तो एतत् संघटय्य संयोगान्तस्य लोपः इत्यत्र पश्यामः चेत् षष्ठ्या निर्दिष्टं पदं भवति संयोगान्तस्य इति पदं, षष्ठ्यन्तं पदं, षष्ठ्यन्तं पदं भवति संयोगान्तस्य इति पदं। तेन निर्दिष्टं किंचन संयोगान्तं पदं, तो तस्य स्थाने विधीयमानः आदेशः लोपरूपः आदेशः। स आदेशः कस्य भविष्यति इत्येव अलोन्त्यस्य इति वदति। अन्त्यस्य अलः स आदेशः भविष्यति। अतः लोपरूपी आदेशः अन्त्यस्य अलः भविष्यति, न तु सम्पूर्णस्य पदस्य स्थाने भविष्यति। तो अतएव संयोगान्तस्य लोपः इति सूत्रस्य अर्थक्रमे लिखितं संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात्। अत्र तदन्तस्य इति पदं यत् अस्ति तदेव अलोन्त्यस्य इति सूत्रसहकारेण आगच्छति। स्पष्टं खलु? स्पष्टं वा? जी। अस्तु, एकवारम् आम् वदन्तु, प्रश्नः अस्ति वा? वदन्तु कृपया। संयुगान्तस्य लोपः अलोऽन्तस्य लोपस्य उदाहरणं यदि वयं पश्यामः चेत् एकमेव भविष्यति वा? नहीं, एतत् एकं न भविष्यति। यतोहि अलोन्त्यस्य इति यत् सूत्रम् अस्ति तत् तत्र सर्वत्र प्रवर्तिष्यते। यत्र कुत्रापि षष्ठ्या निर्दिष्टः भविष्यति। षष्ठ्या निर्दिष्टस्य स्थाने यत्र कुत्रापि आदेशः विधीयमानः भविष्यति तत्र सर्वत्र अलोन्त्यस्य इत्यस्य उपस्थितिः भविष्यति। किन्तु संयोगान्तस्य इति एकं स्थलम् अलोन्त्यस्य का, अलोन्त्यस्य ये जो सूत्र है ये क्या कहता है, षष्ठ्यंत से जो निर्दिष्ट, षष्ठ्यंत के द्वारा निर्दिष्ट जो भी होगा उसके स्थान पर जो कार्य वो अंत को होता है। तो एवमेव बहूनि स्थलानि तादृशानि सन्ति यत्र षष्ठ्यन्तेन आदेशस्य निर्देशः अस्ति, षष्ठ्यन्तेन आदेशस्य निर्देशः वर्तते। तादृशानि बहूनि स्थलानि सन्ति यत्र अलोन्त्यस्य इत्यस्य प्रवृत्तिः भवति। लेकिन संयोगान्तस्य लोपः इति एकं स्थलं भवति अलोन्त्यस्य का। अत्र संयोगान्तस्य लोपः इत्यत्र अस्य आवश्यकता आसीत्, अतः अस्य उल्लेखः अत्र कृतः। अन्यानि अपि उदाहरणानि वयं द्रक्ष्यामः। यदा आयास्यति तदा अहं चर्चयिष्यामि अत्र अलोन्त्यस्य इत्यस्य एकवाक्यता भवति इति। तो एतावता वयं ज्ञातवन्तः। अलोन्त्यस्य इत्यस्य अर्थः स्पष्टः वा? अर्थः कथम् आगतः? अथवा एकवारं पुनः कुर्मः। एतद् इदानीम् अस्तु, न चलति, एतत् त्यजन्तु। अस्ति, तर्हि अलोन्त्यस्य इत्यस्य पश्यामः एकवारं। तो अत्र सुदधाय उपास्य इत्यत्र यकारस्य लोपः इदानीं प्राप्तः अस्ति। किमिति? आम्, उदाहरणमपि यच्छामि। पूर्वम् एतत् पश्यामः, पुनः अहं संयोगान्तस्य लोपः इत्यस्य उदाहरणं दास्यामि। तो सुदेवोपास्य त्यक्त्वा अन्यत् किमपि अन्यदेव दास्यते। यतोहि अस्य प्रसङ्गः अस्ति, अतः अस्य स्पष्टता पूर्वम् अपेक्षिता अस्माकम्। अहम् उदाहरणान्तरम् इदानीमेव दास्यामि संयोगान्तस्य लोपः इत्यस्य। तो किञ्चित् शृण्वन्तु, विषयं शृण्वन्तु पूर्वं। तो अत्र इदानीं यकारस्य लोपः प्राप्तः, स लोपः भवेत्। यकार का यहाँ लोप होना चाहिए, किन्तु एकं वार्तिकम् अस्ति, यणः प्रतिषेधो वाच्यः। यत् यणः प्रतिषेधः वक्तव्यः, यणः लोपः यत्र प्राप्तः तस्य प्रतिषेधः वक्तव्यः। तो अयं यण् भवति, अतः अस्य लोपः न भवति। एवं प्राप्तम् आसीत् किन्तु अस्य लोपः न भवति।
अस्तु पूर्वं तर्हि संयोगान्तस्य लोपः इत्यस्य उदाहरणान्तरं पश्यामः। अत्र एतत् प्रायः हलन्त पुल्लिङ्ग प्रकरणे अस्माभिः बहूनि उदाहरणानि अस्य प्राप्यन्ते, किन्तु एतत् द्वयम् अहं दर्शयामि इदानीं। शब्दः अस्ति अस्माकम् अनड्वान्। अनड्वान् इति रूपं निष्पद्यते। अत्र अनड्वान् इत्यत्र अनडुः शब्दः अस्ति। कः शब्दः अस्ति? अनडुः शब्दः अस्ति। अनेन सुविभक्तिः। पुनः अनड् एतत् आम् इत्यस्य अत्र आगमः भवति। पश्यन्तु, एकं सूत्रमस्ति, चतुरनडुहोर् आमुदात्तः। चतुरनडुहोर् आमुदात्तः। एतेन अनडुः शब्दः प्रायः हलन्तम् अस्ति। तो चतुर् अनडुः शब्दयोः आम् इति आगमः भवति। तो आम् इति मिदागमः अस्ति, अतः मिदचोन्त्यात् परः इति एकं सूत्रमस्ति अस्माकम्। आम् इति आगमः भवति। तो मिदचोन्त्यात् परः। मित् यः आगमः भवति स अन्त्य अचः परे भवति। अंत्य अच से परे होता है वो। तो अनडु आम इति अस्ति। मकारस्य अत्र इत संज्ञा भविष्यति, यतोहि उपदेशः अस्ति। उपदेशे अन्त्यं हलवर्णस्य इत संज्ञा भवति। तो अत्र एतावता एवं जातम्। अन डु आ ह। पुनः सु इत्यत्र उकारस्य लोपः उपदेशे जनुनासिक इत्यनेन पुनः स इति अवशिष्टम्। अनडुः आह स इत्यवस्थायां पुनः सावनडुहः इति अपरं सूत्रमस्ति। सावनडुहः तेन नुमागमः भवति। कः आगमः? नुमागमः। तो अन्त्य अच के बाद नुमागमः अपि मित् आगमः अस्ति, अतः अन्त्य अच के बाद भवति। तो नुम इत्यत्र एवम् अस्ति। तो मकारस्य हलन्त्यम् इत्यनेन इति संज्ञा, पुनः उ इति यदस्ति तस्य उपदेशे जनुनासिक इत्यनेन इति संज्ञा, पुनः नकारः अवशिष्यते। अन डु आ पुनः न ह। पुनः अत्र स अस्ति। अस्य सकारस्यापि लोपः भवति। हलन्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति एकं सूत्रमस्ति। तेन सकारस्यापि इति संज्ञा भवति, लोपः भवति। पुनः अत्र डु आ उकारानन्तरम् आकारः अस्ति। तो अत्र उकारस्य स्थाने कः आदेशः भवतु? कश्चन वक्तुम् अर्हति वा? वकारः। सत्यं। केन सूत्रेण? बहु सुन्दरं। केन सूत्रेण? बहु शोभनं। तो अनड् अनड्वान् एतदेव मार्जयित्वा लिखामि वा? एतद् उ इत्यस्य स्थाने वकारः जातः। पुनः आ इत्यस्य मेलनेन अनड्वान्ः एवं जातं खलु? अत्र पश्यन्तु, इदानीम् अयं संयोगः अस्ति न वा? न ह संयोगः अस्ति खलु? यतोहि हलोनन्तरः संयोगः अज्भिरव्यवहितः हलः संयोगसंज्ञा भवति। तो अयं संयोगः अस्ति। पुनः संयोगान्तं पदमयम् अस्ति न वा? पदस्य अन्ते संयोगः अस्ति न वा? तो संयोगान्तं यत् पदं तदन्तस्य लोपः भवति इति अस्माभिः अलोन्त्यस्य इति सूत्रसहकारेण ज्ञातं। तो तदन्तस्य संयोगान्तं यत् पदं पूर्णं तस्य तदन्तस्य तस्य अन्ते यः अस्ति तस्य लोपः भवति। केन सूत्रेण?
संयोगान्तस्य लोपः। आम, संयोगान्तस्य लोपः इत्यनेन। तो हकारस्य लोपः जातः, तो अनड्वान् इति रूपम् अस्माकम् आगतम्। स्पष्टं खलु? स्पष्टमस्ति? आम्। तो एवं किम् अस्ति, यथा झलां झस् झषि इत्यपि स्वतन्त्रं न प्रयुज्यते, सूत्रान्तरे न मतलब इत्युक्ते सूत्रान्तरस्य कार्यं यदा भवति तदनन्तरमेव तस्य प्रसक्तिः, तथैव अयं संयोगान्तस्य लोपः यः भवति स अपि कार्यान्तरप्रवृत्त्यानन्तरम् एव प्रवर्तते। अन्याः प्रक्रियाः पूर्वं भवन्ति। ततः परं यदा संयोगान्तं पदं निष्पद्यते तदा संयोगान्तस्य लोपः इति सूत्रम् उपतिष्ठते। तेन पदस्य संयोगान्तस्य पदस्य अन्त्यस्य लोपः भवति। यतोहि अलोन्त्यस्य इत्यनेन अन्त्यस्य स्थाने स लोपः आदिष्टः। तो अन्यदपि उदाहरणं द्रष्टुं शक्नुमः। यथा अनड्वान् आसीत् तथैव मघ्वान्, मघ्वन् शब्दः अपि भवति, इत्युक्ते मघ्वा इत्यपि रूपं भवति। पुनः मघ्वन् इत्यस्य मघवत्री इति त्रिजवदादेशेन मघ्वान् इति रूपं निष्पद्यते। तत्रापि संयोगान्तस्य लोपः इत्यस्य परिस्थितिः अस्माभिः द्रष्टुं शक्यते। एतस्य पूर्णां प्रक्रियां न दर्शयामि, केवलं यत्र संयोगान्तस्य लोपः प्राप्तः तदेव दर्शयामि केवलं। द्वितीयम् उदाहरणं मघ्वान् इति भवितुम् अर्हति। अत्र का परिस्थितिः उत्पद्यते चेत् मघवन् पूर्णं फलकं न दृश्यते। इदानीं दृश्यते? जी अस्तु। तो द्वितीयम् उदाहरणं वयं पश्यन्तः स्मः संयोगान्तस्य लोपः इत्यस्य। तो मघवान् इति रूपम् अस्माकं निष्पद्यते। अत्र अहं सम्पूर्णां प्रक्रियां न दर्शयामि, केवलं तत् स्थलं दर्शयामि यत्र संयोगान्तस्य लोपः इति सूत्रं प्रवर्तते। तो मघवन् पुनः त पुनः स इत्येवं स्थितिः अत्र आगच्छति। तो स इति तु सु इत्यस्य सकारः अस्ति, अतः अस्य हलन्याभ्यो दीर्घादित्यनेन लोपः। पुनः मघवन् त, न त इति संयोगः भवति अस्माकम्, अतः अत्र संयोगान्तस्य लोपः इति सूत्रं प्रवर्तते। तो संयोगान्तं यत् पदं मघवन्त इति पदं, तस्य अन्तस्य लोपः भवति। तो अन्ते कः विद्यते? तकारः। तो तकारस्य अनेन लोपः क्रियते। स्पष्टं वा? इन्द्रस्य कृते मघवा शब्दः प्रयुज्यते। इन्द्रस्य कृते अनड्वान् इत्युक्ते एतत् वृषभः भवति खलु, ऋषभः। अनड्वान् बैल् इति उच्यते खलु, स एव भवति अनड्वान्। अस्तु, तो अग्रे चलामः इदानीं। तो संयोगान्तस्य लोपः इति सूत्रस्य अर्थः अत्र लिखितः। संयोगान्तं यत् पदं तदन्तस्य लोपः भवति इति अस्माकं स्पष्टं खलु। अत्र तदन्तस्य इति पदं कथम् आगतम् इत्यपि अस्माभिः दृष्टं। तो एतत् अग्रिमं सूत्रं यदासीत् अस्माकम् अलोन्त्यस्य इति, तद्बलेनैव आगतम् आसीत्। पुनः अलोन्त्यस्य इत्यस्य अर्थः कथं कृतः आचार्येण तत् पठामः किञ्चित्। तो अत्र लघुसिद्धान्तकौमुद्यां लिखितं षष्ठी निर्दिष्टो अन्त्यस्य अल आदेशः स्यात् इति किञ्चित् मार्जयित्वा लिखितम्। अत्र पश्यामः कथम्। अस्माभिः किं कृतमासीत्? षष्ठ्या निर्दिष्टस्य स्थाने विधीयमानः आदेशः
अन्त्यस्य अलः। अयम् अर्थः कथम् आगतः इति तु अस्माभिः ज्ञायते, इति अस्माभिः ज्ञायते। पुनः अत्र कथम् अर्थः कृतः, षष्ठी निर्दिष्टो, षष्ठी निर्दिष्टस्य अत्र समासः कृतः। तो षष्ठी समासानन्तरं षष्ठी निर्दिष्टस्य अलः, निर्दिष्टस्य निर्दिष्टो अन्त्यस्य, पुनः निर्दिष्टस्य अन्त्यस्य इति कृतं। षष्ठ्या निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इत्येव उक्तं केवलं। षष्ठ्या निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्थाने विधीयमानः इत्यादिकम् एभिः नोक्तं स्पष्टतया। तो षष्ठ्या निर्दिष्टस्य अन्त्यस्य इत्यत्र समासः कृतः। तो षष्ठी निर्दिष्टो अन्त्यस्य इत्येवम् अत्र रूपं कृतम्। षष्ठी निर्दिष्टो अन्त्यस्य इत्येवं जातम्। अन्त्यस्य पुनः अलः, अन्त्यस्य अलः, अन्त्यस्यालः, अत्र दीर्घसन्धिः कृता। अन्त्यस्य अलः पुनः आदेशः स्यात्, स्यात् इति क्रिया अस्ति। इत्येवम् अत्र अर्थः प्रतिपादितः वर्तते, किन्तु अस्य अर्थः स्पष्टतया अयम् अवगन्तव्यः। पुनः अग्रे पश्यामः। तो लिखन्ति इति यलोपे प्राप्ते, इति यलोपे प्राप्ते, कुत्र यलोपे प्राप्ते इति चेत् सु द ध य इत्यत्र यलोपः प्राप्तः इति अस्माभिः चर्चितं खलु। तो इति यलोपे प्राप्ते यणः प्रतिषेधो वाच्यः। इति यलोपस्य अत्र प्राप्तिः आसीत्, किन्तु तदानीं पुनः वार्तिककारः वचनं करोति यणः प्रतिषेधो वाच्यः, अर्थात लोप प्रसंगे यणः प्रतिषेधः वक्तव्यः। तो अत्र सुदधय इत्यत्र यकारः यण् भवति, अतः अस्य प्रतिषेधः उच्यते, लोपस्य प्रतिषेधः अत्र एभिः उच्यते। तो यणः प्रतिषेधो वाच्यः इत्येवं प्रकारेण अस्यार्थः भवति। यत् तु यणः प्रतिषेधो वाच्यः इति यदुक्तं, किं सर्वत्र यणः लोप प्रतिषेधः वक्तव्यः वा? तो तथा न वक्तव्यम्। तो कुत्र कुत्र भवेत्, यतो हि अत्र संयोगान्तस्य लोपः इत्यस्य प्रसंगः चलति, अस्य सूत्रस्य प्रसंगः चलति। तो संयोगान्तं यत् पदं तदन्तं यदा यण् भविष्यति तदा तस्य लोपस्य प्रतिषेधः वक्तव्यः। कि संयोगान्तस्य लोपः, इस सूत्र का यहाँ प्रसंग चल रहा है ना। तो यणः प्रतिषेधो वाच्यः, इसका अर्थ क्या होगा कि संयोगांत जो पद सु द ध य इत्यादि संयोगांत जो पद, उसके अंत में जब यण रहेगा और उसका संयोगांत लोप प्राप्त होगा, तब उसका लोप ना हो ऐसा कहना चाहिए। अर्थात संयोग के अंत में जब यकार विद्यमान होगा तत्र च संयोगान्तस्य लोपः इत्युक्ते पदान्ते संयोगस्य अन्त्यः यण् यदा भविष्यति तदा तस्य प्रतिषेधः वक्तव्यः यण्। तो संयोगान्तस्य पदस्य एवं कर्तुं शक्यते। यणः प्रतिषेधो वाच्यः इत्यस्य अर्थः संयोगान्तस्य पदस्य अन्त्यावयवः पश्यन्तु, संयोगान्तस्य पदस्य अन्त्यावयवः यदा यण् तदा तस्य लोपस्य प्रतिषेधः वाच्यः। तदा किं वाच्यं? तदा तस्य
लोपस्य अथवा तदा संयोगान्तस्य लोपः इति सूत्रस्य प्रतिषेधः वक्तव्यः इत्यपि वक्तुं शक्यते। इति यणः प्रतिषेधो वाच्यः इत्यस्य अर्थः निष्पद्यते। यतोहि संयोगान्तस्य लोपः इत्यस्यैव बाधनाय अयम् आगच्छति, अतः यस्य निषेधः क्रियते तेन एकवाक्यतयैव तस्य निषेधकस्य अर्थः भवति। जो निषेध करने वाला शास्त्र है, जो शास्त्र निषेध करता है, वो जिसका निषेध कर रहा है उसके साथ एक वाक्यता होकर ही उसका अर्थ निष्पादन होता है। अतः यणः प्रतिषेधो वाच्यः, ये जो वार्तिक है ये संयोगान्तस्य लोपः इस सूत्र का निषेध कर रहा है, अतः उसके साथ एक वाक्यता करके ही हम इसका अर्थ समझेंगे। तो संयोगान्तस्य पदस्य अन्त्यावयवः, संयोगांत जो पद उसका अंत्यावयव जब यण होगा तो तदा तस्य यणः, तब उस यण का प्रतिषेध कहना चाहिए, अर्थात तदा तस्य यणः प्रतिषेधः वक्तव्यः, लोप प्रतिषेधः वक्तव्यः। अयम् अर्थः स्पष्टः खलु? अस्तु, तो अग्रे उदाहरणं दत्तं सुध्युपास्यः। अत्र इदानीम् एभिः वर्णसंयोगः कृतः, सुदधय उपास्यः इति वयं लिखन्तः आस्म। तो अत्र वर्णसम्मेलनेन दकारानन्तरं धकारः पुनः सुध्युपास्यः इति रूपं निष्पद्यते। तो सुध्युपास्यः अस्य स्थाने अयमपि शुद्धं, सुध्युपास्यः इत्यपि शुद्धं, यतोहि अनचिच इति एकवारं प्रवर्तते, एकवारं च न प्रवर्तते। अनचिच इति वैकल्पिकं विधानं करोति खलु, अतः एकवारं सुध्युपास्यः इति रूपमपि शुद्धं भविष्यति। पुनः धकारद्वयं यदा भविष्यति तदा पूर्वं झलां झषि झषि इत्यस्य प्रवृत्तिः, तदनन्तरं संयोगान्तस्य लोपः इत्यस्य प्राप्तिः भवति, किन्तु अन्ते यण वर्तते, अतः यणः प्रतिषेधो वाच्यः इत्यनेन तस्य निषेधः क्रियते। इत्येवं प्रकारेण सुध्युपास्यः इत्यत्र वर्णसंयोगेन रूपम् इदं निष्पद्यते। पुनः उदाहरणम् अस्ति मध्वरिः। मध्वरिः मध्वरिः इति पश्यामः कथं जातमिति। मधु अरिः इति अस्य विच्छेदः अस्ति। पुनः अत्र पश्यामः अचः परस्य मधु, अत्र पूर्वं यण कुर्मः। अत्र किं भविष्यति? उकारस्य स्थाने कः आदेशः भविष्यति? वकारः। तो अत्र एतद् रूपं जातं म ध व अरिः। पुनः अत्र पश्यामः अनचिच इति सूत्रमस्ति। अचः परस्य यरो द्वे वा स्तः न त्वचि इति उच्यते। तो अचः परस्य यर् प्रत्याहारे धकारः आयाति न वा? आयाति खलु, तो अयं यर् अस्ति। अचः परस्य यरः, अस्मात् पूर्वम् अच अस्ति न वा? यर् से अस्ति, कुत्र अस्ति? मकारानन्तरम् अत्र अकारः अस्ति खलु, अयम् अस्ति पूर्णं रूपम् अस्य। तो अचः परस्य यरः, अच परे यर् अस्ति, यरः द्वित्वं भवति, अस्य किं भविष्यति? द्वित्वं भविष्यति, द्वे भविष्यतः। द्वित्वम् इत्यस्य अर्थः मया उक्तः आसीत् द्विरुच्चारणम् इति। द्विरुच्चारणं तु अस्य द्विरुच्चारणं भविष्यति, किन्तु एकं कंडीशन् इतोपि अस्ति अनचिच इत्यस्य। अचः परस्य यरः तु भविष्यति, किन्तु अचि परे न तु अचि।
तो वकारः अच् अस्ति वा? नास्ति खलु, तो अच् नास्ति। तो अनचि च इत्यस्य अत्र स्थलं सुस्पष्टं। तो अनचि च इत्यस्य अत्र प्रवृत्तिः भविष्यति, तो धकारद्वयम् अत्र निष्पत्स्यते। तो म ध ध व पुनः अरिः। पुनः किं सूत्रं प्रवृत्तं भविष्यति अत्र? झलां झष् झषि आसीत् वा? झलां झष् झषि। आम्, अयं झल् अस्ति खलु, अयं झष् अस्ति। झल् अस्ति, झष् अस्ति। तो झलां स्थाने झष् भवति, तो धकारस्य स्थाने कः झष् भविष्यति? किं झष्? दकारः। आम्, सुन्दरं। तो एकैकस्य उदाहरणमपि मिलति खलु अत्र। तो पश्यामः, म द ध व अरिः मध्वरिः इत्येवम् अत्र किं रूपं दत्तं? मध्वरिः इत्येव रूपं दत्तं। तो अत्र एतावता म द ध व अरिः इति जातं। म द ध व अरिः। अत्र संयोगान्तस्य लोपः इति कथं न प्रवर्तते? मध्वरिः इत्येव रूपं जातं। तो संयोगान्तं यत् पदं मधुरिः इति भवेत्, तदन्तस्य लोपः। अस्तु, अत्र संयोगान्तस्य लोपः इति कथं न प्रवर्तते इति अहं श्वः वदिष्यामि। अस्तु, अत्र प्रायः किमपि भवेत् तद्वयं श्वः द्रक्ष्यामः। पुनः धात्रंशः इति अस्ति। किं रूपम् अस्ति? धात्रंशः। अत्रैव वर्णसंयोगेन एभिः मध्वरिः इति रूपं निष्पादितम्। इति रूपम् अत्र निष्पन्नम्। अत्र संयोगान्तस्य लोपः इति किमर्थं न प्रवृत्तम् इति चिन्तनीयम्। अहमपि चिन्तयिष्यामि, श्वः वदिष्यामि। पुनः धात्रंशः किं रूपम् अस्ति? धात्रंशः। धात्री अंशः। धात्री पुनः अंशः। अत्र तु स्पष्टं खलु। अत्र धिकारस्य स्थाने कः आदेशः भविष्यति? रकारः। तो तर इत्यनयोः योगेन त्र भविष्यति, अतः धात्रंशः इति रूपम्। अत्र किमपि अन्या कापि प्रक्रिया न प्रवर्तमाना अस्ति। धात्रंशः। पुनः लाकृतिः इति अस्माभिः प्रायः कृतं रि आकृतिः। अत्र रि इत्यस्य स्थाने कः आदेशः? लकारः आदेशः। तो लाकृतिः इति रूपं निष्पद्यते। एवं प्रकारेण अत्र इको यणचि इति सूत्रं यत् पूर्वम् उक्तम् आसीत्, तस्य कानिचन उदाहरणानि अत्र दत्तानि। अत्र अस्य तत् इको यणचि इति सूत्रं प्रथमम् आसीत् अस्माकम् अच सन्धि प्रकरणस्य, किन्तु उदाहरणम् अत्र दत्तम् इति कश्चन प्रष्टुम् अर्हति। तो किम् अस्ति? मध्ये यानि सूत्राणि सन्ति, किं किं सूत्रम् आगतं? तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रम् आगतं। तो सा तु भवति परिभाषा सूत्रम्। तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रं परिभाषा सूत्रम्। परिभाषायाः सूत्रार्थकरणे एव सहायता भवति। पुनः प्रयोगनिष्पादने तस्य सूत्रार्थद्वारकम् एव साहाय्यं, साक्षात् साहाय्यं न भवति। अतः तस्मिन्निति निर्दिष्टे पूर्वस्य मध्ये अस्ति। स्थानेन्तरतमः इति सूत्रं यदागतं तत् आदेशविषये नियमविधातुम्। अयमपि सन्धि इत्युक्ते संहिताकार्यविधायकं सूत्रं नास्ति। संहिताकार्यविधायकं सूत्रं केवलम् इको यणचि इत्येव एतावता आगतम्।
पुनः अनचि च इति सूत्रम् अस्ति। एतदपि सूत्रं संहिताकार्यं न करोति, अपि तु द्वित्वकार्यं करोति अयम्। अतः अस्यापि मध्ये व्यवहितत्वात् काचित् हानिः नास्ति। पुनः झलां झष् झषि, अयं तु प्रसंगवशात् केवलम् अत्र झष्त्वकार्यम् अत्र दर्शितम्। यद्यपि अयं विषयः हल सन्धेः विषयः, यतोहि हल वर्णानाम् अत्र संयोगेन पुनः रूपान्तरं निष्पद्यते, अतः अयं हल सन्धेः विषयः। किन्तु सुध्युपास्यः इति प्रयोगस्य चर्चा जायमाना आसीत्, अतः झलां झष् झषि इति सूत्रम् उपात्तम् अत्र। पुनः तस्मिन्नेव क्रमे संयोगान्तस्य लोपः इति सूत्रस्य आवश्यकता आपतिता, अतः अस्यापि चर्चा कृता। पुनः संयोगान्तस्य लोपः इति सूत्रस्य स्पष्टार्थं कर्तुम् अलोन्त्यस्य इत्यस्य आवश्यकता आसीत्, अतः अलोन्त्यस्य इति सूत्रम् अपि अत्र स्थापितम्। तो एवं प्रकारेण अस्माभिः दृश्यते एतावता अस्माभिः 6-7 वा यानि सूत्राणि पठितानि तेषु केवलम् इको यणचि इत्येव सूत्रं संहिताकार्यविधायकम्। अतः अस्य प्रसंगवशात् यानि सूत्राणि आगतानि तेषाम् उल्लेखानन्तरं पुनः इको यणचि इति सूत्रस्य उदाहरणं दीयमानम् अस्ति इति अस्य उत्तरं दातव्यम्। पुनः अग्रे तो अयम् इको यणचि इत्यनेन यत् संहिताकार्यं तदेव यणसन्धिः इत्युच्यते। का सन्धिः उच्यते? यणसन्धिः। अस्माभिः अच सन्धेः एतत् यदा परिचयः क्रियमाणः आसीत् तदा अस्माभिः एतत् चर्चितः आसीत् यत् अच सन्धेः एकः भेदः यणसन्धिः अपि भवति। अतः यणसन्धेः इदानीं पूर्णता भवति। पुनः श्वः वयम् अयादिसन्धिं पठिष्यामः। अस्तु, तावत् धन्यवादः।